राम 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 सर्वेभ्यः अष्टाध्यायीकक्षार्थं स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। First we will begin with the practice session. Those who would like to chant, kindly raise your hands. Muttulakshmi Bhagini. अथ कति सूत्राणि कण्ठस्थीकृतानि? सम्पूर्णम् अध्यायं कण्ठस्थि अध्यायः सम्पूर्णः? न द्वितीयपादः, सारी, प्रथमद्वितीयपादौ। अस्तु प्रारब्धः। अथ पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः सिचिवृद्धि परस्मैपदेषु अतो एकं क्षणं मध्ये पृच्छामि वा? अस्तु। सनिग्रहगुहोश्च कृसृभृवृस्तुद्रुसृश्रुवो लिटि श्वीदितो निष्ठायाम् आदि यस्य विभाषा आदितश्च विभाषा भावादिकर्मणो नेरध्ययने वृत्तम् वादान्तशान्तपूर्णदस्तस्पष्टाच्छन्नज्ञप्ताः दस्तास्पष्ट इति नास्ति। वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषास्वनां हृषेर्लोमसु सोमेह्वरितः अपरिहृताश्च ग्रसितस्कभितस्तभितो वरूत्रीरुज्ज्वलिति ग्रसितस्कभितस्तभितोत्तभितरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च अर्धधातुकस्येड्वलादेः स्नुक्रमोरात्मनेपदेषु आत्मनेपदनिमित्ते ग्रहोलिटि दीर्घः वृतो वा न लिङि सिचि च परस्मैपदेषु इट्सनिवा तीशसः लुभरुषरिषः सनीवन्तर्धभ्रश्च दम्भुश्रीस्रुयुर्नु भरज्ञपि सनां क्लिशत्वा निष्ठयोः पुंश्च वसति क्षुधोरिट् अंचेः पूजायाम् उपदेशे जन्मनासिक इत्येव आगच्छति। एकनिमिषम्। उपदेशे अचस्तास्वत् संघुषास्वनाम् इति अस्ति। अचस्तास्वत्तल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूथा ततन्थ जगृह्म
ववर्तेति निगमे विभाषा त्रिचतुरोः त्रिचतुरो स्त्रियां तिसृचतस्र अचिरऋतः जराया जरसंज्ञतरस्यां त्यदादीनामः अस्तु धन्यवादः धन्यवादः सम्यक् उक्तम् इतोपि अभ्यासः करणीयः सम्यक् उक्तम् First I will ask those who are memorized. Sandala Bhagini, I will come to you later. Arun Kumar Mohdaya. नमांसि महोदय। नमस्कारः। सम्पूर्णं कण्ठस्थीकृतं किल? आं महोदय, द्वितीयं पादं किल? आमाम्। आं महोदय, आम्। वदब्रज वदव्रज हलन्तस्याचः नेति क्ष्म्यन्तक्षणस्वस जागृणिष्वेदिताम् ऊर्णोतेर्विभाषा अतो तितुत्र हलादि तितुत्रथतसीसुरकसेषु च तितुत्रथसीसुसरकसेषु च What is the next sutra, Mahodaya? एकाच एका च उपदेशेऽनुदात्तात् श्रयुकः किति सनिग्रहगुहोश्च पुनः पुनः श्रयुकः एकाच किति उपदेश श्रयुकः किति सनिग्रहगुहोश्च कृसृभृवृस्तु सुश्रुवो लिटि कृभ्रुसृवृदुसृश्रुवो लिटि कृसृभृ कृसृभृवृस्तु सुश्रुवो दृशुश्रुवो लिटि पुनः कृसृभृवृस्तु दृश्रुश्रुवो लिटि सुश्रुवो लिटि it comes शुश्रुवो लिटि शुद्धस्वान्त स्वान्तध्वान्त स्वान्त शुद्धस्वान्तध्वान्त लग्नम्लिष्ट विरिब्धफाण्टबाढानि मन्थमनस्तमसक्ता विस्पष्टश्रया स्वरानायासभृशेषु धृषिषसि दृशिशशि वैयात्ये दृढस्थूलबलयोः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः आर्धधातुकस्येद्बलादेः स्नुक्रमोरणात्मनेपदनिमित्ते ग्रहो लिटि दीर्घः वृतो वा न लिङ्गि सिचि च परस्मैपदेषु जृव्रश्च्योक्त्वी उदितो वा शेषिचि कृतच्छ्रिदच्छ्रिदच्छ्रिदनृतः गमेरिट् गमेरिट् परस्मैपदेषु न वृद्भ्यश्चतुर्भ्यः वस्वेकाजाद् घसाम् I don't know why I'm stucking so much. वस्वेकाजाद् घसाम् लिङ्गसलोपोऽनन्त्यस्य ईडजनोर्ध्वे च लिङ्गसलोपोऽनन्त्यस्य वस्वेकाजाद् घसाम् विभाषा सृजिदृशोः I don't know, Mahodaya. I will come back again. Okay. विभाषा सृजिदृशोः इडत्यर्थं व्यजतीनां वस्वेकाजाद् घसाम् विभाषा गमहन विदविषाम् विभाषा गमहन विदविषाम् सनिं सनिवांसं रुद्धनोस्ये अंजेसिचि स्तुसु धून्व्यः परस्मैपदेषु सम्यक् अलं महोदय धन्यवादः सम्यक् उक्तम् इतोपि अभ्यासः करणीयः धन्यवादः श्रीविद्या Namaste. नमस्ते have you memorized the entire pada Yes. okay yama rama
यमरमनपातां सक्च स्मिपूङ्ग्रन्वशां सनि किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशस्ये ईडजनोर्ध्वे च लिङ्गसलोपोऽनन्त्यस्य अतो येयः आतोनितः आनेमुक् ईदासः अष्टन आविभक्तौ रायो हलि युष्मदस्मदोरनादेशे द्वितीयायां च प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूयवयौ जसि त्वाहौसौ तुभ्यमह्यौ ङै तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरो स्त्रियां अचस्तास्वत् अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूता तथन्त जगृम्भववर्धेति निगमे जगृम्भववर्धेति निगमे जगृभ्म बभूथा ततन्थ जगृभ्म जगृम्भववर्धेति निगमे जगृभ्म फर्स्ट भ जगृभ्म जगृभ्मववर्धेति निगमे विभाषा सृजिदृशोः इडस्त्यर्थव्ययतीनां वस्वेकाजाद्घसां विभाषागमहन श्वीदितो विदितोनिष्ठायां यस्य विभाषा आदितश्च विभाषाभावादिकर्मणोः क्षुब्धस्वान्तध्वान्तलग्नं लिष्टं नेड्वशीकृति नेड्वशीकृति तितुत्र तथसि सुसरकसेषु च एका च उपदेशेऽनुदात्तात् श्ल्युकः किति सनिग्रहगुहोश्च अर्धेः अर्धे सन्निविभ्यः अभेश्चाविदूर्ये नेरध्ययने Have you memorized with numbers? Yes. Okay, 33rd sutra. सोमे ह्वरितः ग्रसितस्कभितस्तभितोत्तभितचत्तविकस् 52 वसति 52 सुधोरित Hmm. अंचेः पूजायां लुभो विमोहने 91 नलुत्तमो वं 91 91 मपर्यन्तस्य युवावौ द्विवचने यूयवयौ जसि त्वाहौसौ तुभ्यमह्यौ ङै तव ममौ ङसि 118 त्वमावेकवचने किति च सिचिप्रभाविस्मन्यचस्ता स्वधातो जरायाष्टादश इति पाणिनीयसूत्रपाठे सप्तमाध्याये 85 रायो हलि युष्मदस्मदोरनादेशे द्वितीयायां च प्रथमायाश्च 120 What? 120 After teacher. huh? Did you say 120? Yes, There is nothing there. very good, very good. Okay, 43 ऋतोभा 43 ऋतश्च संयोगादेः स्वरति सूति सूयति धून्योदितो वा रधादिभ्यश्च निरः कुशः इन्निष्ठायाम् उत्तम सम्यक् उत्तम, well practiced. सम्यक्, धन्यवादः. धन्यवादः. Anyone else who has memorized the entire pada? Shrikriti Narayana, how many have you memorized? 60 Mahodaya. 60. Okay. Anyone else who has memorized? Okay. So now, who wants to chant by reading, you can raise your hand. Okay.
First, I will ask those who have not chanted in the previous session. I don't see any new person here. Prasanna Bhagini. Namaskara Mhoday. Namaskara. Uchpada. Second pada. Sichivruttih parasmai padeshu atolrantasya vadavrajahalantasya chaha neti Mehyantakshanasvasha jagrunishveditam urnotervibhasha ato haladerlakhoho nedvashikruti titutratatha sisusarakaseshu cha eka cha upadeshenudattat shrukah kiti sanigraha guhoscha कृस्रुभ्रुवृस्तुद्रुस्तुस्रुवो लिटि श्वीदितो निष्ठायां यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः क्षुब्धस्वान्तद्वान्तलग्नं लिष्टविरिब्धपाण्टबाठानि मन्तमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु थुषि ससि वयात्ये दृढस्थूलबलयोः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः ಧನ್ಯವಾದ ಧನ್ಯವಾದ 19th ಸೂತ್ರ ದೃಶಿ ಶಸಿ ವೈಯಾತ್ ಶಸಿ ದೀರ್ಘ ಮಹೋದಯ ಅನ್ಯತ್ ಸರ್ವಂ सम्यक् अभ्यस्तमपि well recited. Next, anyone else who has not chanted in the previous session? I see the familiar names raising your hands. Anyone else who would like to chant? Please don't be shy. When you chant in the class, your pronunciation and your confidence will increase. So only we have multiple practice sessions along with the teaching. So I would like you to kindly try to speak out, try to chant in the class. Anyone else? Subbalakshmi Bhagini. Namaskara. Start from 21. प्रभौ परिवृढः कृच्छ्रगहनयोः कषः घुषिरविशब्दने अर्धे सन्निविभ्यः अभेश्चाविदूर्ये नेरध्ययने वृत्तं वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषास्वना Can you tell Vadanta again? वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः Uttama. ऋष्यमत्वरसङ्घुषास्वनाम् क्षम्यतां हृषेर्लोमसु अपचितश्च हृवरेश्चन्दसि अपरिहृताश्च सोमे हरितः ग्रसितस्थभितोत्तचत्त विकस्ता विशस्तृ शंस्तृ शास्त्रु तरितृ तरुतृ वरुतृ वरुतृ वरूत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च आर्धधातुकस्येड्वलादेः स्नुक्रमोरनात्मनेपदनिमित्ते ग्रहोलिटि दीर्घः वृतो वा नलिङ्गि सिचि च परस्मैपदेषु इट् सनिवा लिङ्गि सिच धन्यवादः भगिनि. धन्यवादः महोदय. Anyone else? Anyone else who would like to chant? Kindly raise your hand. I'm waiting for others who have not chanted to raise your hand. There are a few of you who have raised your hand, but I want to give chance. I want to ask others also. Anyone else? I think everyone is shy. Okay. Sandala Padmavati Bhagini. Sandala Padmavati Bhagini. इट्सनिवा लिंसि च वात्मने पदेषु ऋतश्च संयोगादे स्वरति सूति सुयाति दूनूदितो वा रदादिभ्यश्च निरकुशः इण्निष्ठायां तीशसः लुबरुषरिषः
सनीवन्तर्तभ्रजदम्बु श्रीस्फ्रूयूर्न वरज्ञपि सनां क्लिशत्वानिष्टयोः पुनश्च वसति क्षुदोरिटो अञ्चे पूजायां लुभो विमोहने जुव्रश्यो लिटि जुवश्चो त्वी उदितो वा से सिचि कृतच्युत त्रुदनृतः गमेरित् परस्मैपदेशो न वृद्ध्यश्चतुर्भ्यः तासि च क्लुपः अचस्तावत्तल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूततन्त जगृग्म पवर्तेति निगमे विभाषा Alam bagini. Alam. Dhanyavadah. Dhanyavadah. Samyak uktam. So, धन्यवादः one of the learners have asked, even if we did not have the time to practice, can we chant now? Definitely, you can chant now. This is the time to practice. Even if you have not practiced, it's okay. Even if you make mistakes, it's okay. No one is perfect. Every one of us makes mistakes. So don't be afraid or don't be shy to chant here. Even if you make mistakes, it's okay. So anyone else who would like to chant, kindly raise your hand. Ane Bhagini. Namaste. What is the Namaskar. number, please? Sorry? What is the number? 61. 61. अचस्तास्वत्थल्य नितो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूथा ततन्थजगृभववर्धेति निगमे विभाषा सृजिदृशोः इडत्यर्तिव्ययतीनां वस्वेकाजाधसाम् it is ghasam, it's not dhasam, is it? वस्वेकाजाद्घसां विभाषागमहनविदविषां सनिवांसं ऋद्धनोस्येः. It is gha or dha? Gha. Here it is dha. Dha. Okay, it's written the So same. here it looks as though it is same, but here if you observe, maybe I will zoom a little. I read from another. Okay. Oh, is it okay? But in most of the books, this is the problem. Yeah. So here, if you see, this line is not attached to dha. So I'll just write how this is written. Yeah. So this is written like this. So this here we have a space. This space is there. So if you see here we have space. If we have space, then this is dha. If we don't have space, then it is gha. So yes, here, if you see Vasvekajad Ghasam, it is written like this. Yes. This is how it is written. So here you don't have any space. So that is gha. So But in this font, it is not very distinctively visible. You have to zoom it a lot. But yes. that is how it is. It has to be written. Yes, thank you for explaining. Ridhanosye anje sichi. Dhanyavadah Bhagini. Dhanyavadah. Dhanyavadah Samyak Uttam. Anyone else? I know some of you have raised your hands. Kindly excuse me. I want to ask those who have not chanted till now, at least the second pada, if you have not chanted, kindly raise your hand. There are many people who attend regularly, but it is unfortunate that we are unable to hear to your voice. So kindly unmute or raise your hand. I will ask you to unmute. And you need not worry. If you are not very confident, you can just chant 10 sutras. You need not even tell 20. Just 10 sutras. Anyone else? I would not like to call out names,
So I'm just seeing if you volunteer yourself. Aparna Bhagini. Namaste ji. Namaskar. Sorry, I lost you. Bhagini. Aparna Bhagini. Asmi Pura Kirascha Panchabhyah Rudhabhifyah Sarvadhatuke Ishasya cha Linga Saloponantyasya Atho Yeyah Atho Nitah Ane Muk Dasaha Bhagini, धन्यवादः. सम्यक् उक्तं. धन्यवादाः. Well recited. Next anyone? Last 38 sutras. Would anyone else would like to volunteer? Shyamala Bhagini. Shyamala R. Yeah, I was not able to unmute. Namaste, Mahadev. Namaskar. Yeah. Ato, Start from 18. ato ngit. Atongitah. Ato ngit. Ane muk. Idasah ashtana vibhaktau. Ashtana avibhaktau. Rayo hali युष्मदस्मदो रणादेशे द्वितीयायां च प्रथमायां च द्विवचने भाषायां प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूयवयौ जसि त्वाहौ सौ तुभ्यमभ्यौ ञयि तव ममौ ञसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च only two, yeah. प्रत्ययोत्तरपदयोश्च only two, yeah. Pratyayottara. प्रत्ययोत्तरपदयोश्च त्रिचतुरो त्रियां त्रिचतुरो स्त्रियां त्रिसृच्चतरसु अचिर ऋतः जराया जरसंज्ञतरस्यां त्यदादीनामः किमक्कः कुतिहो वाति तदो ओके धन्यवादः सम्यक् उक्तं, well recited. Next Narayana Swami Mahoday. तदोसावनत्ययोः आदस औ सुलोपश्च इदमो महादश्च यस्सौ इदोय पुंसि अनाप्यकः हलिलोपः मृजे वृद्धिः अचोङ्निति अत उपधायाः तद्धितेष्वचामादेः किति च सिचि प्रभौ इत्सनि अचस्तास्वद्आतो जराया अष्टादश इति पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः. उत्तम, सम्यक् उक्तं, धन्यवादाः. Just give me 2 minutes. I'll be back. सर्वैः सम्यक् उक्तं. Now we go to the third पादः. इदानीम् अस्ति वा?
अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः देविकाशिंशपादित्यवाड्दीर्घसत्रश्रेयसामात् देविका शिंशपादित्यवाड् दीर्घसत्रश्रेयसामात् देविका शिंशपादित्यवाड् दीर्घसत्रश्रेयसामात्. So in the previous session, before that also, Mahodaya was telling, especially in this online class, wherever we have the Sanyukta Akshara, the first letter is not clearly heard. So, for example, here if you see Dityavad Dirgha, Da is not heard usually when we chant. For us, we would be thinking we are chanting, but for the opposite person, it will not be heard. So, whenever you are telling, kindly stress on the Ditva, that is the Sanyukta Akshara, the first letter of the Sanyukta Akshara. So, here Devika शिंशपादित्यवाड् दीर्घसत्रश्रेयसामात् देविका शिंशपादित्यवाड् दीर्घसत्रश्रेयसामात् देविका शिंशपादित्यवाड् दीर्घसत्रश्रेयसामात् एकयमित्रयुप्रलयानाङ्यादेर्यः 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 नैबाभ्यां पदान्ताभ्यां पूर्वौतुताभ्यामैच नैवाभ्यां पदान्ताभ्यां पूर्वौतुताभ्यामैच नैवाभ्यां पदान्ताभ्यां पूर्वौतुताभ्यामैच. Bihan, from next time, from next class, if you have a headphone or an earphone, kindly wear it. In between, some letters are not clearly heard. Okay. Dwaradinancha न्यग्रोधस्य च केवलस्य न कर्मव्यतिहारे स्वागतादीनाञ्च श्वादेरिङि पदान्तस्यान्यतरस्याम् उत्तरपदस्य अवयवादृतोः I'm unable to hear you properly. Is it my problem? Can someone else, Arun Kumar Mavya, are you able to hear properly? Vihan's voice. Shri Kruti, Yes, he is clear. No, Mohadi, it's not clear. His voice is not clear. It is breaking. So, Vihan, do you have a earphone or headphone now currently? Can you wear it? In between, some letters are missing. Okay. By the time he comes, Sai Smriti, she is also not there. So, Muktulakshmi Bhagini, would you like to repeat? अस्तु महोदय. किञ्चित् श्रुतिं तत्र अधः करोमि. सुसर्वार्धाज्जनपदस्य दिशो मद्राणां प्राचाङ्ग्रामनगराणां
प्राचाङ्ग्रामनगराणां संख्याया संवत्सरसङ्ख्यस्य च संख्याया संवत्सरसङ्ख्यस्य च संख्याया संवत्सरसङ्ख्यस्य च वर्षस्या भविष्यति वर्षस्या भविष्यति वर्षस्या भविष्यति परिमाणान्तस्या संज्ञाशाणयोः परिमाणान्तस्या संज्ञाशाणयोः परिमाणान्तस्या संज्ञाशाणयोः जे प्रोष्ठपदानां जे प्रोष्ठपदानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च हृद्भगसिन्ध्वन्ते पूर्वपदस्य च हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनां च अनुशतिकादीनां च देवताद्वन्द्वे च देवताद्वन्द्वे च नेन्द्रस्य परस्य नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य दीर्घाच्च वरुणस्य प्राचान्नगरान्ते प्राचान्नगरान्ते जङ्गलधेनुबलजान्तस्य विभाषितमुत्तरम् जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा अर्धात् परिमाणस्य पूर्वस्य तु वा अर्धात् परिमाणस्य पूर्वस्य तु वा तत्र परिमाणस्य पूर्व इति मास्तु अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहणस्य ढे तत्प्रत्ययस्य च नयशुचीश्वरक्षेत्रज्ञकुशलनिपुणानां पुनः तत्रापि शुचीश्वरक्षेत्रज्ञकुशल नयश्चुचीश्वरक्षेत्रज्ञकुशलनिपुणानां यथा तथा यथा पुरयोः पर्यायेण यथा तथा यथा पुरयोः पर्यायेण यथा पुरयोः पर्यायेण हनस्तो चिन्नलोः आतो युक्चिन्कृतोः नोदात्तोपदेशस्य मान्तस्यानाचमेः नोदात्तोपदेशस्य जनिवध्योश्च अर्तिह्रीक्लीरीक्नूयीक्ष्मायातां पुङ्नौ
ईक्ष्मायातान् पुङ्नौ अर्तिह्रीव्लीरीक्नुयि ईक्ष्मायातां पुङ्नौ अभ्यासः अपेक्षितः। शाच्छासाह्वा शाच्छासाह्वाप्यावेपाञ्युक् शाच्छासाह्वाव्यावेपाम्युक् शाच्छासाह्वाव्यावेपाम्युक् वेपाञ्युक् शाच्छासाह्वाव्यावेपाम्युक् वो विधूननेजुक् वो विधूननेजुक् लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने भियो हेतुभयेषुक् भियो हेतुभयेषुक् स्फायो वः शदेरगतौतः रुहः पोन्यतरस्याम् प्रत्ययस्थात्कात् पूर्वस्यात इदाप्यसुपः प्रत्ययस्थात्कात् पूर्वस्यात इदाप्यसुपः न यासयोः उदीचामातस्थाने यकपूर्वायाः उदीचामातस्थाने यकपूर्वायाः भस्त्रैषाज्ञात्वा स्वाननं पूर्वाणामपि भस्त्रैषाजाज्ञाद्वा स्वानं पूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां ठस्येकः इषु सुक्तान्तात् कः ध्यानस्ति वा लब्धं वा अण्णा तत् मैक् सौण्ड् इन्क्रीस् कृतवान् इदानीं सम्यक् श्रूयते वा श्रूयते पश्यामः चजोः कुघिण्यतोः ञङ्क्वादीनाञ्च होहन्तेर्निणिन्नेषु अभ्यासाच्च हेरचङि संलिटोर्जेः विभाषाचेः नक्वादेः अजिव्रज्योश्च
अजिव्रज्योश्च अजिव्रज्योश्च भुजन्युब्जौ पाण्युपतापयोः भुजन्युब्जौ पाण्युपतापयोः भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे प्रयाजानुयाजौ यज्ञाङ्गे प्रयाजानुयाजौ यज्ञाङ्गे वञ्चेर्गतौ वञ्चर्गतौ वञ्चर्गतौ ओक उचः के ओक उचः के ओक उचः के न्य आवश्यके न्य आवश्यके न्य आवश्यके यजया च रुच प्रवचर्चश्च यजया च रुच प्रवचर्चश्च यजया च रुच प्रवचर्चश्च वचो शब्दसंज्ञायाम् वचो शब्दसंज्ञायाम् वचो शब्दसंज्ञायाम् प्रयोज्यनियोज्यौ शक्यार्थे प्रयोज्यनियोज्यौ शक्यार्थे प्रयोज्यनियोज्यौ शक्यार्थे भोज्यं भक्ष्ये भोज्यं भक्ष्ये भोज्यं भक्ष्ये घोर्लोपोलिल्टि वा घोर्लोपोलेटि वा घोर्लोपोलेटि वा ओतश्यनि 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 सस्याचि क्षस्याचि क्षस्याचि लुग्वादुहदिहलिह गुहामात्मनेपदे दन्त्ये लुग्वा दुहदिहलिह गुहामात्मनेपदे दन्त्ये लुग्वा दुहदिहलिह गुहामात्मनेपदे दन्त्ये तत्र गुहामात्मने गुहाम्मा इति मास्तु गुहामात्मने तत्र द्वित्वं नास्ति मकारस्य द्वित्वं नास्ति लुग्वा दुहदिहलिह गुहामात्मनेपदे दन्त्ये लुग्वा दुहदिहलिह गुहामात्मनेपदे दन्त्ये लुग्वा दुहदिहलिह गुहामात्मनेपदे दन्त्ये शमामष्टानां दीर्घश्यनि शमामष्टानां दीर्घश्यनि शमामष्टानां दीर्घश्यनि ष्ठिवुक्लमुचमां शिति ष्ठिवुक्लमुचमां शिति ष्ठिवुक्लमुचमां शिति क्रमः परस्मैपदेषु क्रमः परस्मैपदेषु क्रमः परस्मैपदेषु इषु गमीयमाञ्छः इषु गमीयमाञ्छः इषु गमीयमाञ्छः आघ्राध्मास्थाम्नादाण्दृश्यत्ति सत्तिशतसदां पिब जिघ्र धमतिष्ठमनयच्छ पश्यर्च्छ धौषीयसीदाः पाघ्रात्मास्थाम्नादाण्दृश्यर्ति सर्ति शतसतां पिब जिघ्रधमतिष्ठमनयच्छ पश्यर्च्छ धौषीयसीदाः पाघ्रात्मास्थान्मादाण्दृश्यर्ति सर्ति शतसदां पिब जिघ्रधमतिष्ठमनयच्छ पश्यर्च्छ धौषीयसीदाः न्याजनोर्जा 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 क्वादीनां ह्रस्वः वादीनां ह्रस्वः वादीनां ह्रस्वः मीनातेर्निगमे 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 मिदेर्गुणः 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 जुसि च जुसि च जुसि च
सार्वधातुकार्धधातुकयोः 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 जाग्रो विचिण्णल् ङित्सु जाग्रो विचिण्णल् ङित्सु जाग्रो विचिण्णल् ङित्सु पुगन्तलघूपधस्य च पुगन्तलघूपधस्य च पुगन्तलघूपधस्य च नाभ्यस्तस्याचिपिति सार्वधातुके नाभ्यस्तस्याचिपिति सार्वधातुके नाभ्यस्तस्याचिपिति सार्वधातुके भूसुवोऽस्तिङि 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 उतो वृद्धिर्लुकि हलि उतो वृद्धिर्लुकि हलि उतो वृद्धिर्लुकि हलि ऊर्णोतेर्विभाषा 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 गुणोपृक्ते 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 तृणः इम् तृणः तृणः इम् ब्रुव ईट् ब्रुव ईट् ब्रुव ईट् यङो वा ञङो वा ञङो वा तुरुस्तु संयमः सार्वधातुके तुरुस्तु संयमः सार्वधातुके तुरुस्तु संयमः सार्वधातुके अस्ति सिचोपृक्ते अस्ति सिचोपृक्ते अस्ति सिचोपृक्ते बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि रुदश्च पञ्चभ्यः रुदश्च पञ्चभ्यः रुदश्च पञ्चभ्यः अड्गार्ग्यगालवयोः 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 अधः सर्वेषाम् अधः सर्वेषाम् अधः सर्वेषाम् आतो दीर्घो यङि आतो दीर्घो यङि क्षमता अतो दीर्घो यङि अतो दीर्घो यङि अतो दीर्घो यङि सुपि च सुपि च सुपि च बहुवचने झल्येत् बहुवचने झल्येत् बहुवचने झल्येत् ओसि च ओसि च ओसि च आङि चापः आङि चापः आङि चापः सम्बुद्धौ च सम्बुद्धौ च सम्बुद्धौ च अम्बार्थनद्योर्ह्रस्वः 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 ह्रस्वस्य गुणः ह्रस्वस्य गुणः ह्रस्वस्य गुणः जसि च जसि च जसि च ऋतोङि सर्वनामस्थानयोः ऋतोङि सर्वनामस्थानयोः ऋतोङि सर्वनामस्थानयोः घेर्ङिति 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 आण्णद्याः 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 याडापः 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 सर्वनाम्नस्याढ्रस्वश्च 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 विभाषा द्वितीया तृतीयाभ्याम् विभाषा द्वितीया तृतीयाभ्याम् विभाषा द्वितीया तृतीयाभ्याम् ङेरां नद्यां नीभ्यः ङेरां नद्यां नीभ्यः ङेरां नद्यां नीभ्यः इदुद्भ्याम् इदुद्भ्याम्
इदुद्भ्याम् औत् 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 अच्छघेः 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 आङोनास्त्रियाम् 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 देविका देवतास्फायो भुजमीनातेरतो दीर्घो विंशतिः देविका देवता स्फायो भुजमीनातेर् देविका देवता स्फायो भुजमीनातेरतो दीर्घो विंशतिः पुनः देविका देवता स्फायो भुजमीनातेरतोर्दीर्घो विंशतिः पुनः सम्यक् शृणोतु देविका देवतास्फायो भुजमीनातेरतो दीर्घो विंशतिः देविका देवता स्फायो भुजमीनातेरतो दीर्घो विंशतिः देविका देवता स्फायो भुजमीनातेरतो दीर्घो विंशतिः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः सम्यक् धन्यवादाः क्षम्यतां टुडे ऐ एक्सीडेड by 5 minutes सर्वेभ्यः धन्यवादाः पुनः अग्रिमकक्षायां मेलिष्यामः येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः लोकाः समस्ताः सुखिनो भवन्तु सर्वेभ्यः धन्यवादाः।